पंचसप्तति श्लोक पर्यन्तम् अधीतमासीत्। ओम धवलनलिनराजत चंद्रमध्ये निषण्णं करधतवरपाशं साभयं साङ्कुशं च अमृतवपुषमिन्दुक्षीरवर्णं त्रिनेत्रं प्रणमतसुरवन्द्यं अंशुसंवादयन्तं गलनमृतरसार्द्रं चन्द्रवग्न्यर्घनेत्रं स्वकरकलितमुद्रा वेदपाशाक्षमालां स्फटिकरजतमुक्ता गौरमीशं नमामि। रोहित जी, रोहित, ओ रोहित, एसी चालू है। विंशतितमे अधिकारे जी मंत्राणां वर्णनम् आसीत् यत् मंत्राः इतरेभ्यः वर्णेभ्यः यद्विशिष्टाः यतो हि ते सर्वे भगवता परमेश्वरेण निर्मिता प्रवर्तिताश्च। मंत्रवादः केन करणीयं? मंत्रवादस्य यः मंत्र प्रयोगादिकं करोति तस्य लक्षणानि तानि सन्ति। कीदृशेभ्यः मंत्रः प्रयोक्तव्या, अवरेभ्यः अन्येभ्यः कथं न प्रयोक्तव्या इति अस्माभिरधीतम्। और ये उत्तमां सिद्धिं मोक्षम् इच्छन्ति एकान्ततः मुमुक्षवः सन्ति तेभ्यः मन्त्रप्रयोगः नैव करणीयः। तेभ्यः मन्त्रप्रयोगः मंत्रवादो न कर्तव्य इत्याह परमेश्वरः। परमेश्वरस्य आज्ञा वर्तते यत् मुमुक्षुभिः ये उत्तमां सिद्धिं यद् शाश्वतं स्थानं प्राप्तुम् इच्छन्ति तेभ्यः काम्ये न प्रसज्जितव्यम्। अनुग्रहार्थं कदाचित् भूपतीनां स्वकटम्बस्य अनुग्रह इत्यादि रीत्या वरं कुर्यात्, कदाचित् न प्रबन्धेन यदि कुर्यात् विनश्यति। यदि केनचित् अवरेण हेतुना मन्त्रवादः क्रियते तर्हि तस्य प्रयोक्तुरेव तावत् अनिष्टं भवति। जी पुरा देवातिदेवेन शिवेन परमात्मना सृष्टा यनेन विधिना विचरन्ति दशो दिशा। इमे सर्वे ये बाधा उपद्रावकाः सन्ति औपसर्गिकाः इति रौद्रसृष्टि सम्बन्धात् इमे जेतुं दुष्कराः। तो मंत्री मंत्रवादी मंत्रिभिः येषां निग्रहः न क्रियते किन्तु बलिदानादिभिः येषां प्रसादनं क्रियते। दृष्टा स्वयं भवा पूर्वं मन्त्राश्चामोघशक्तयः सप्तकोट्यस्तु वरिणो वशिना प्रतिवक्षिका इति यः अस्माभिः अधीतमासीत्। तत्प्रभावाच्च बलिनो मन्त्राश्चामोघशक्तयः तद्वीर्या पूरिता सर्वे शेषावरणास्तु केवला। मृत्युजित्तेन चाख्यातः सर्वमन्त्रेश्वरः विभुः न यस्य कश्चित् मंत्रो वा विद्यां वा आज्ञां विलङ्घयेत् स्मरणाच्च पलायन्ते सिंहस्यैव मृगादयः। तो मंत्रवादः इति यत् प्रोक्तं तत्र अन्यमन्त्रविषये मृत्युजित् मंत्रविषये एवं प्रोक्तं यत् मृत्युञ्जय मंत्रस्य वैशिष्ट्यं मन्यमन्त्रेभ्यः वैशिष्ट्यम् ईदृशं वर्तते यत् सर्वमन्त्रवीर्यभूतः सर्वेषाम् अन्येषां मन्त्राणां वीर्यभूतः शक्तिभूतः यत् मन्त्रः वर्तते मृत्युजित् मंत्रः तेन चाख्यातः सर्वमन्त्रेश्वरः विभुः न कस्यचित् मंत्रो वा विद्या वा आज्ञां विलङ्घयेत्। तो अस्य मंत्र मृत्युजित् भगवतः आज्ञां कश्चिदपि यतो हि मृत्युजित् मंत्रः परमेश्वरस्य वीर्येण परमेश्वरेण सर्वमन्त्राणाम् ईश्वरः प्रभुः वर्तते, अतएव अस्य आज्ञा केनचित् लङ्घयितुं न शक्यते।
न चास्य कश्चित् मंत्रो वा विद्यां वा आज्ञां विलंघये स्मरणाच्च पलायन्ते सिंहस्यैव मृगादयः। तो अन्ये सर्वेपि ये अवरमन्त्रिभ्यः ये उपद्रावकाः भवन्ति ते सर्वे अस्य मृत्युजित मंत्रस्य स्मरणे नैव यथा सिंहस्य दर्शने नैव मृगादयः पशवः पलायन्ते भिया तद्वत् ते पलायन्ते। तत्त्वविदं मंत्रा मंत्रयितारो मंत्राक्रम्याश्च मंत्र सर्वमंत्राश्च यस्याज्ञा वशगास्ते तदान्तरं जयति शांकरं नेत्रम। तो नेत्रनाथस्य मंत्राः मंत्रयितारः ये मंत्रं प्रयुञ्जन्ति मंत्रवादिनः मंत्र आक्रम्याः मंत्रेण यः आक्रम्यः साध्यः सर्वमंत्राश्च ते सर्वे यस्य वशगाः तदान्तरं मंत्रेषु यः अंतर्भूतं सः शांकरं नेत्रम अर्थात भगवान नेत्रनाथः जयति। जयति सपरिस्पंदा पाठ्यक्रमे 20 अधिकारपर्यन्तम् एव वर्तते, तथापि अध्येयम्। जयति सपरिस्पंदा आनंदांदोलनलीलया मंत्रतत्त्वं त्रितत्त्वात्मा तंत्र यत नेत्रमैश्वरम्। मंत्रा किमात्मकादेव भगवती पृच्छति सर्वमंत्राश्चेति यदधिकारान्त उपक्षिप्तम् तन्निर्णयाय मंत्रसत्त्वं तावत् जिज्ञापयिषु देवी उवाच। मंत्र एतावता मंत्र इति प्रोक्तं यत्क्वापि मंत्राः इति बहुवचन निर्देशेन तत् सर्वेषामपि मंत्राणां लक्षणं भवति। तो मंत्राः अर्थात मृत्युजित व्यतिरिक्ता ये मंत्राः सन्ति यद्वा मृत्युजित आहत्य सर्वे अन्ये मंत्राः कति सन्ति 7 महामन्त्राः 7 द्वासप्ततिकोटि वा। ते मंत्रा किमात्मकाः किं स्वरूपा कीदृशा किं प्रभावा कथं शक्ताः केन वा संप्रचोदिताः देवी पृच्छति। ते मंत्राः कीदृशाः अर्थात किमिव दृश्यन्ते कीदृशा निराकारा कर्तारो न केनापि केनचित् दृश्यन्ते साकारापि कुंभकृतवत् सर्वकर्तारो दृश्यन्ते। तो ते मंत्राः कीदृशाः सन्ति। मंत्रकृद्भ्यः यः कः प्रभावो भुक्ति मुक्ति दोष प्रशमको नित्यो येषाम्। कथं केन प्रकारेण शक्ताः तेषां प्रवर्तनं तत्र अभीष्ट संपादने येषां सिद्धिः येषां कार्यं कथं भवति कथं समर्थाः भवन्ति कथं केन प्रकारेण शक्ताः यतो निर्विकारस्य निराकारस्य व्योमवत् न शक्तता। मंत्राणां शब्दात्मकत्वात् शब्दस्य आकाशगुणत्वात् निराकारस्य आकाशस्य शक्तता न भवति। अतश्च तन्मूलापि कर्तृता कथं मंत्राणां कर्तृत्वं कथं भवति। आकृतिमत्वे अवच्छिन्नस्य मलिनस्य अस्वातन्त्र्यात् का शक्तिः। यदि निराकाराः शब्दात्मका एव केवलाः यदि आकृतिः यदि मंत्राणाम् आकारः स्यात् तर्हि मंत्राणाम् आकारमत्वेपि अवच्छिन्नस्य तो यदि आकृतिः तो तर्हि मलिनाः और अस्वतन्त्रा भविष्यन्ति तर्हि तेषां शक्तिः कथम्। अशरीरस्य च नानुग्रहादौ कर्तृत्वम्। शरीरस्य अनुग्रहादौ कर्तृत्वं नास्ति नापि परमेश्वरप्रयोजकत्वम् उत्पन्नम्। अत एव अनाकृतेः परमेश्वरस्यापि यदि आकृतिः तर्हि तेषां मलिनस्य आकृतिः आकृतिमत्वम् अवच्छिन्नत्वे अस्वातन्त्र्यम्। यदि आकृतिः नास्ति निराकाराः तर्हि अनुग्रहादौ तेषां कर्तृत्वं न सिद्ध्यति नापि प्रयोज्यत्वम् उपपन्नं परमेश्वरेण येऽपि एतेषां परमेश्वरः अपि एतान् प्रयोक्तुं न शक्ष्यति। अत एव अनाकृतेः परमेश्वरस्यापि कथं शक्तत्वं प्रचोदकत्वं च इति आशयेन केन वा सम्प्रोचिता इति युक्तम्। मंत्राणां
केन संचोदिता तदाक्रम्य बला करणानीव देहिनां, ये मंत्राः मंत्रेश्वराः इत्यादिभ्यः मंत्राः प्रेर्यन्ते, प्रचोद्यन्ते। तत्सर्वं पार्वती भगवती नेत्रनाथं पृच्छति। शुभात्मका चेद्देव व्यापका शून्यरूपिणः क्रियाकारणहीनत्वात् कथं तेषां कर्तृता। शिवात्मकत्वात् व्यापकाः यदि शिवात्मका मंत्राः तर्हि ते व्यापकाः शून्यरूपिणः भवितव्याः, क्रियाकरणहीनाः तो तेषां कर्तृता अर्थात् मंत्राणां स्व कार्यादिजनकत्वे सामर्थ्यं न भविष्यति। अमूर्तत्वात् कथं तेषां कर्तृत्वं चोपपद्यते। यदि अमूर्ताः तर्हि तेषां कर्तृत्वं न सिद्ध्यति। विग्रहेण विना कार्यं कः करोति वद प्रभो। विग्रहं शरीरं विना कः कश्चित् करपादादि निरवयवत्वात् करपादादि सावयवत्वस्यैव कर्तृत्वम् अर्थक्रियाकारित्वं प्रसिद्धम्। बिना न कश्चित् कार्यं कुर्वन् दृष्टः एवं शिवस्यापि यनमन्त्रप्रचोदकत्वं तद् कथमित्यनेनैव आक्षिप्तम्। एवं प्रायं न श्रुत्यन्तविदां मतं ते गुणवत एव कर्तृत्वम् इति ईश्वरोपासनाम् अगुणब्रह्मोपासीति मत्वा अकर्त्रैव निस्तिमितं सांख्यपुरुषकल्पम् अद्वयं ब्रह्म इच्छन्ति। श्रुत्यन्तविदां मतम् औपनिषदाः वेदान्तिनः। तो शिवस्य एवं शिवस्यापि यन्त्रमन्त्रप्रचोदकत्वं तत् कथम् इति न सिद्ध्यति। न दृष्टो ह्यः शरीरस्य व्यापार परमेश्वर शरीरणो यतो बन्धः कथं बद्धस्य कर्तृता। अशरीरस्य निरवयवस्य कर्तृत्वं नास्ति। सशरीरस्य संकुचितत्वात् बद्धस्य कर्तृता न भवति। किंचित् कर्तृत्वं भवति, स्वातन्त्र्यं न भवति, स्वातन्त्र्येण कर्तृत्वं न भवति। किंच शरीरित्वादेव शिवमन्त्रादिवर्गो मलिन इति मलिनत्वाद् अस्वतन्त्रो लुप्तशक्तिर्विभाव्यते। लुप्त कला विलुप्त विभवः सन् स पशुस्मृतः। उक्तं हि पशुर्नित्यो यमूर्तो ज्ञो निष्क्रियः। बद्धस्य कर्तृता कथं न भवति। बद्धस्य तर्ह्येव यतो हि कला विलुप्त कलादि विभवः यस्य प्रलुप्यते लुप्तशक्तिर्भवति तस्य कर्तृता न भवति। किंचित् कर्तृत्वं भवति, सर्वकर्तृत्वं तस्य न भवति। श्रीकरणागमे उक्तं पशुरनित्यो यमूर्तज्ञो निष्क्रियः। अतस्य शक्तिहीनस्य कर्तृत्वं विरुद्धं सर्ववस्तुषु। क्वचित्वंशे कुंभकार पशुरिवास्तु किं तेन तदित्थं किमात्मका किं स्वभावा कीदृशा कथं सत्ता। ये तो शिवदृष्टि इत्यस्मिन् अधीतं शिवदृष्टिकाव्ये शिवदृष्टि शास्त्रे अस्माभिः अधीतं। जी। तत्र शिरः कटिः पादा कटिः शिरः कटिः करादि चालनं यद् भवति तस्य कुंभकारस्य तो तस्य न महर्धमञ्जर्यामास तद् केवलं मध्यस्थस्य तस्य केवलं यथा मध्यस्थः भवति ऋणादौ ऋणस्य दाने कश्चित् मध्यस्थः भवति तस्य तद्वद् भवति। तो क्वचित् अंशे कुंभकार पशोरिवास्तु मंत्राणां सर्वकर्तृत्वम् ईश्वरस्यैव किन्तु ये मंत्रस्य ये ऋणादौ यः मध्यस्थः भवति ऋणदाने तस्य किंचित् अधमर्ण्यत्वं भवति। अधमर्ण्यत्ववत् कुंभकार पशुरिवास्तु किं तेन तदित्थं किमात्मका किं स्वभावा कीदृशा कथं शक्ता केन वा प्रचोदिता इति शाम्भवत्वे प्रश्नपञ्चकं स्फुटीकृतम्। शक्तिहीनस्य कर्तृत्वं विरुद्धं सर्ववस्तुषु। अत्र एषु शैवागमेषु यत् वस्तुतः कुंभकारस्य घटादि कर्तृत्वं भवति तत् केवलं तस्य मध्यस्थस्य ऋण अधमर्ण्यत्ववत् भवति।
वस्तुतः तस्यापि कर्तृत्वं नास्ति। सर्वकर्तुः सर्वकर्तुः परमेश्वरस्य एव तावत् आपाततः कर्तृत्वं भवति। एवं शिवात्मका मंत्रा कथं सिद्ध्यन्ति वस्तुतः अथ चेत् शक्तिरूपास्ते कस्य शक्तिस्तु कीदृशी। तो मंत्रा यदि शक्ति शिवात्मकाः तर्हि तेषां वस्तुतः सिद्धिर्न भविष्यति, और यदि शक्तिरूपाः तर्हि कस्य शक्तिस्तु कीदृशी सा शक्ति कस्य शक्ति भविष्यति, और कीदृशी सा शक्तिः येन मंत्राः यन्मयाः मंत्राः स्वव्यापारे प्रवर्तन्ते। शक्ति किं कारणं देव कार्यं तस्याश्च कीदृशं यावत् न शक्तिमान् कश्चित् कस्य शक्तिर्विधीयते। तो स्वरूप शक्तेः मंत्रात्मकत्वं शक्ति मतः वा मंत्रात्मकत्वम् इति देवी पृच्छति। और अस्वतंत्रा न प्रसिद्धेत विना सिद्धेन केनचित् असिद्धेन तु यत् साध्यं तदसिद्धं प्रचक्षते। स्वातंत्र्येण सिद्धेन विना स्वतंत्राः कस्यापि सिद्धिर्न भवति। यदि यत् असिद्धे साध्ये साध्यम असिद्धेन यत् साध्यं भवति तत् असिद्धम् एव इति कथ्यते। वस्तुशून्या न चैवात्र शक्तिर्वै विद्यते क्वचित् शक्तिरूपास्तु ते मंत्रा केवलास्तु विपर्ययाः। केवला वस्तुशून्या न चैवात्र शक्तिर्वै विद्यते क्वचित्, ये शक्ति ही वस्तुशून्या क्वापि न विद्यते। ते मंत्राः केवलाः शक्तिरूपाः। केवला शक्तिरूपा इति अस्पष्ट शांभव धाम शक्ति मात्रात्मका मंत्रा इत्ययं विपर्ययो भ्रमः। यतः सिद्धेन केनचित् वह्निना इव धर्मिणा विना दाहकत्वादि धर्मरूपम् एव न कदाचित् स्वतंत्रा शक्तिः प्रसिद्ध्यति। तो शक्तिर्वै केवला शक्तिरूपा इति शांभवधाम शक्ति मात्रात्मका मंत्रा इति केवलं भ्रममात्रं। तेन यत्पुरा प्रोक्तं यत् न सिद्ध्यति यत् साध्यं तदसिद्धं प्रचक्षते। शक्तिरूपास्तु ते मंत्रा केवलास्तु विपर्यया। केवला मंत्र शक्तिरूपाः तदसिद्धं यदसिद्धेन साध्यते पुरा प्रोक्तं। न चा अतीन्द्रियापि काचिदसौ शक्तिमत्वस्तु विना अस्ति इति न शाक्ता अपि मंत्राः। मंत्रा केवला शाक्ताः न भवन्ति। आणवत्वम् अपि विकल्पयितुम् आह। अथ चेत् आणवा मंत्र अथ मंत्राणां शांभवार्थात् केवलं शिवरूपाः भवति शांभवा। केवला शक्तिरूपाः पुरा निरस्तम् आणवरूपम् अणुरूपाः इत्यपि। अथ चेदाणवा मंत्रा विग्रहाकार रूपिणः आत्मस्वरूपाः विख्याता मलिना बलिनो नहि। यदि मंत्राः शक्तिरूपा न भवन्ति इत्यपि प्रोक्तम्, और आणवापि न भवन्ति यतो हि आणवाः तत्र संकुचित विग्रह आणवाः भवन्ति। तो विग्रह रूपिणाः यदि मंत्राः ते मलिना बलिनो नहि मलेन मल संपर्कात् तेषा ते प्रभवितुं शक्ताः न भवन्ति। मलिनो मलिनस्यैव प्रक्षालयति कस्यकः। यदि स्वतः मंत्रा आणवाः यदि मंत्रा आणवाः इति मन्येत चेत् तर्हि स्वतः मलिनाः संकुचिताः ते अन्यान् कथं प्रक्षालयिष्यन्ति। अन्येषां प्रक्षालयति कस्यकः। कः कस्य मलं प्रक्षालयति। स्पष्टम्? जी। न सिद्धा ह्याणवा मंत्रा केवलाः परमेश्वरः। केवला परमेश्वर। आणवापि मंत्रा न भवन्ति शाक्तापि न भवन्ति। अतः केवला परमेश्वर। तस्य कथमन्यान् केवलीकुर्युः कथं वा साध्यं साधयेयुः इत्याशयेन तत्त्वत्रयं विना अस्तित्वं विरुद्धं वस्तुसन्ततेः युक्तिरेवात्र वक्तव्या प्राणिनां हितकाम्य। आगमेषु न विना त्रितत्त्वं किञ्चिदस्ति इत्युच्यते। अत्र आगम तत्त्वत्रयं विनास्तित्वं विरुद्धं वस्तुसन्तते। अस्मिन् प्रसंगे आगमे मन्ये नरशक्ति शिव इति
त्रितत्वं भविष्यति। यद्वा पशु पाश और पतिः एवं त्रितत्वं भविष्यति। यदि आणव इति शाम्भव आणव शाक्त इति उपायत्रयम् अपि त्रितत्वेन क्वचित् उल्लिखितं। परप्रमात्र प्रमेयात्मतां विना किञ्चिदुपपद्यते। युक्तिरेवाग अत्र वक्तव्या प्राणिनां हितकाम्यया। कथं दृश्यन्ते बलिनो मंत्रा अप्रधृष्यासुरासुरै सर्वानुग्राहकत्वेन सर्वदा सर्वगा शिव संक्षेपतो महादेव संशयं तो वदस्व मे तत्तः परतो नान्यत् कश्चित् अस्ति जगत्पते। मंत्राः किमात्मानः कीदृशाः सन्ति शाम्भवाः शाक्ताः आणवाः तत्सर्वं मत्कृते ब्रूहि इति देवी परमेश्वरं प्रार्थयति। कथमेतदुपपद्यत इति यः सम्यक् विचाररूपा युक्तिरेव सर्वहृदय प्रत्यायिका तदुक्तं सौरभे शास्त्रे। याचिद् व्यापाररूपैव युक्तिः सर्वत्र साधनं भोगे वाप्यथवा मोक्षे तस्मात् तत्रादृतो भवेत्। चिद् व्यापार रूपा या युक्तिः भवति सर्वत्र साधनं भोगस्य साधनं वा स्यात् मोक्षस्य साधनं वा स्यात् तस्मात् तत्र आदृतो भवेत्। अस्य युक्तिः सा चिद् व्यापार रूपा या युक्तिः तो यदि भोगे वा मोक्षे वा सर्वत्र उभयत्र आदृतः भवेत् सा युक्तिः। न च तद्युक्त विचारतो मंत्रा नोपपद्यन्ते मा उपापादिशत इति वाच्यम्। तत्र युक्ति या प्रोक्तं चिद् व्यापार रूपा या युक्तिः वर्तते सा एवं विचारतः मंत्रा नोपपद्यन्ते मा उपापादिशत इति वाच्यम्। अर्थात चिद् व्यापार रूपा युक्तिरेव मंत्राः युक्तयः मंत्रा दृश्यन्ते बलिनो मंत्रा अप्रधृष्यासुरासुरैः सुरासुरैः अप्रधृष्या मंत्राः भवन्ति सर्वानुग्रहकत्वेन सर्वदा शिवाः। सर्वगा सर्वव्यापकाः सर्वदाः अकालकलिताः सर्वानुग्राहकत्वेन ते सुरैः असुरैश्च अप्रधृष्याः दर्शयितुं दुष्कराः सर्वे मंत्रा बलिनः दृश्यन्ते। तो यतो हि मंत्रा बलिनः अतएव येषां निरवयवत्वम् इत्यादिकं सर्वं निरस्तम्। संक्षेपतो महादेव संशयं तु वदस्व मे त्वत्तःपरतरो नान्यः कश्चिदस्ति जगत्पति ब्रूहि सर्वं महेशान यदि तुष्टोऽसि मे प्रभु। हे महादेव स्वात्मानं संक्षेपता संशयमिदं वद संशय विषयं निश्चिनु। यतो हि न त्वदन्यः प्रकृष्टो निर्णेता कोऽप्यस्ति अतो यथा प्रश्नितं सर्वं ब्रूहि इति श्रुत्वैवं श्रुत्वा श्री भगवान् उवाच। अहो प्रश्नो महागूढ़ो न पृष्टोऽहं तु केनचित् चोदितं तु मया सर्वं सर्वशास्त्रेषु सर्वदा न विन्दन्ति विमूढास्तु माययाच्छादिताय सदा। तत्त्वत्रयं विना वस्तु मंत्रो वक्तुं न युज्यते। अत्र तत्त्वत्रयम् इति पदेन तत्त्वत्रयं विना वस्तु मंत्रो वक्तुं न प्रयुज्यते अथ प्रश्नितं निर्णयति। तो पृष्ठुः पृष्ठित पर्वती भगवती पृष्ठरी वर्तते तस्याः प्रश्नम् अतीव तस्य बहुकारपूर्वकं भगवान् नेत्रनाथः प्रत्युत्तरं ददाति। तं चाहं न केनचित् पृष्टः मया तु यदत्र वक्तव्यं तत्सर्वं सर्वशास्त्रेषु उक्तं तत्सर्व मयापि यत् प्रत्युत्तरं दीयते अत्येव गूढ़त्वात् तत्केवलं शास्त्रोक्तम् एव मया अत्र उच्यते। सर्वकालं मायया आच्छादितास्तु जना वैमुख्यात् न लभन्ते। त्वं तु विदितशास्त्र सतत्वापि विमूढजनान् अनुकम्पयैव प्रकाशयितुम् इच्छति। स्वतः भगवत्याः शास्त्रेषु विदितशास्त्रज्ञः स्वतः सा विदितशास्त्राः तथापि लोकानुग्रहाय एव त्वं पृच्छसि इति पार्वतीं
पार्वत्याः बहुकारपूर्वकं भगवान् शिवः प्रत्युत्तरं ददाति। तत्त्वत्रयं विना वस्तु मंत्रो वक्तुं न शक्यते, आस्तां तावत् जगत् सर्वं तत्त्वहीनं न सिद्ध्यति। तत्त्वत्रयं विना वस्तु, तत्त्वत्रयं विना वस्तु मंत्रो वक्तुं न शक्यते। मंत्राणां तत्त्वत्रयीं विना मंत्राणां स्थितिरेव न भवति। कथं न भवति? यतो अत्र मननत्राण धर्म का ही मंत्र ज्ञान क्रिया शक्ति सतत्व शक्ति अणुपक्ष निष्ठा अपि शक्तेः शक्तिमद अव्यतिरेकात् शाम्भवा अपि इत्यर्थः। तत् दण्डापूपीय न्यायः, दण्डापूपीय न्यायः आस्तां तावत् जगत् सर्वं तत्त्वहीनं न सिद्ध्यति। दण्डापूप न्यायः भवति एकस्मिन् दण्डस्य अग्रे अपूपा निबद्धाः, तो निपतिते दण्डे अपूपापि निपतितः। तदवत् प्रकृतो मंत्रवर्गः जगत् सर्वं तत्त्वहीनं न सिद्ध्यति। ये तत्त्वं विना निस्सारमेतदखिलं त्वदृदे यदि स्यात्। तत्त्वं स्वच्छ स्वच्छंद चित्प्रकाशात्मा परमशिवः तत्त्वं। तदैव च विश्वस्य सिद्धिः अप्रकाशात्मनः प्रकाशात्मक सिद्ध्ययोगात्। अप्रकाशात्मना चैत्येन प्रकाशात्मनः सिद्धिर्न भवति। ये तस्य अजड़ प्रमात्र सिद्धि इति ग्रंथः अध्येयं, तत्रस्य बहुविस्तरः वर्तते। इत्थं परचित् प्रकाशात्मत्वादेव त्रितत्व निर्मितं सर्वं यद् किंचित् यद् दृश्यते। अर्थात मंत्राणां त्रितत्वात्म तत्त्वत्रयात्मकत्वम् एतावता प्रतिपादितं। यतो हि तत्त्वत्रयं विना जगति किमपि न सिद्ध्यति। परो हि प्रकाशः स्वाच्य स्वाच्छन्द्याभ्यां, स्वाच्य स्पष्टत्वं, स्वाच्छन्द्यां स्वातंत्र्यां आभ्याम इच्छा शक्ति इच्छा ज्ञान क्रिया। तत्त्वत्रयं किम् अत्र? स्वाच्छ्यात् स्वाच्छ्यं स्पष्टत्वं, तत्र प्रकाशः स्वाच्छ्यम् अर्थात ज्ञानशक्तिः, स्वाच्छन्द्यम् इच्छाशक्तिः, आभ्याम इच्छा ज्ञान क्रिया शक्ति सतत्वत्रय भूमौ स्व अनतिरिक्तम अपि अतिरिक्तम इव ऐषणीय ज्ञेय कार्यात्म जगदाभासयति पश्यन्त्यादिपदेषु इव वाच्यवाचक क्रमं जीवः। अत्र तत्त्वत्रयम् इति ज्ञानेच्छा क्रिया इति रूपेण ज्ञानेच्छा क्रिया रूप तत्त्वत्रयम् इति प्रोक्तम्। अच्छा, तत्त्वत्रय सांख्यदर्शने तत्त्वत्रयम् अनेन लिखितं टीका अनुवादक महाभागेन। दंड अपूप दंडश्च स्थिताः अपूपापि स्थिताः मूषकेन दंडः भक्षितः। केन प्रोक्तं मूषकेन दंडः भक्षितः? तो अनेन न्यायेन अपूपापि भक्षिताः इति अनुमीयते। सहचरितम अपूप भक्षण मर्यादा आयातं भवति इति नियत सामान्य न्यायात् अर्थांतरम आपतति। तत्त्वत्रयं विना देवी न पदार्थो हि विद्यते। तो तत्त्वत्रयात्मका मंत्रा कथं भवितुमर्हन्ति? तत्त्वत्रयं विना पदार्थ एव न विद्यते। तस्मात् तत्त्वत्रयं सर्वं परम चापरमेव च शिवात्मका शक्तिरूपा ज्ञेया मंत्रास् तथाणवाः तत्तत्त्रय विभागेन वर्तन्ते यमितौजसः। तो इहापि शिवशक्ति नर इति अर्थांतरेण एतेषामेव तत्त्वत्रय रूपेण ग्रहणं भवति। पारमेश्वरा इच्छादिशक्ति निविष्टा शिवादिरूपा अतश्च अमितमौजाः सर्वत्र अनुग्रहादौ अप्रतिहतं शक्तत्वं येषां। तदेतत् तत्त्वत्रयात्मकं जगतो वितत्य निरूपयितुम् आह। परम सर्वात्मकं शुद्धं मनाद्यं कारणं ध्रुवम् अप्रमेयम् अनिर्देश्यम् अनौपम्यं मनामयं निराभासं परम शांतं सर्वविषयवर्जितं व्यापकं सर्वतो भद्रं सार्वज्ञादि गुणैर्युतम्। परतत्वं विज्ञान घन संपूर्णं स्वानंदानंदनंदितं
निरानंदम निर्विकल्पम निराचारम निरक्षरम अद्वैतम कल्पनाहीनम चिदघनम चिन्मलापहम चिदचिद व्यापकम ज्ञेयम नित्योदितमनुत्तमम निर्विकारम परम नित्यम निर्मलम निरुपप्लवम सर्वोपमान रहितं सर्वभाव विवर्जितं सर्वरूप कलातीतम अचलम शाश्वतं विभुम सर्वगम सर्वभावस्थं सर्वभूतेषु संस्थितं हृदिस्थं सर्वभूतानां प्रेरकं सर्ववस्तुषु न तेन रहितं किंचित् दृश्यते सुरवन्दिते तस्मात् सर्वगतं विश्वं स एकः परमेश्वरः सर्वज्ञो नित्यतृप्तश्च तस्य बोधो यनादिमान्। ये पंच शक्तयः सन्ति सर्वज्ञत्वं नित्यतृप्तिः अनादिबोधः नित्य स्वातंत्र्यम और नित्य मुलुप्त शक्ति दृक्मत्वम अनंत शक्तिर्महेश्वरः तस्य चेच्छामहेशस्य निर्विकल्प्या कथंचन अमेयत्वाद अनादित्वाद कथं केनोपलभ्यते कार्यतो यनुमानेन वस्तुतः परिभाव्यते कार्यं तस्य पराशक्तिर्यथा सूर्यस्य रश्मयः वह्ने रूष्मेव विज्ञेया यविना भाविनी स्थिता सर्वानंदकरी भद्रा शिर्वस्य इच्छानुवर्तिनी तद्धर्मधर्मिणी शांता नित्यानुग्रहशालिनी विवर्त एतत् सर्वं हि तत्शक्तिर्नान्यतो भवेत्। तस्य परम धाम सर्वात्मत्वाद विशेषण विशिष्टं ज्ञेयं तस्य च इच्छाख्या शक्तिः तादृशी एव कार्यात् जगदुदयादेर अनुमेया कार्यमपि तस्यैव भगवतः परशक्तिरभिन्नैव पराद्वितीया शक्तिरभिन्ना एव तेन सर्वमेतत् परमेशशक्तिर्विवर्तो विचित्रात्मतया वर्तनम् इतीदमत्र सर्वात्मना तात्पर्यं पदार्थस्तु परं यत् प्रकृष्टं प्रकृतत्वं मृत्युजित्तत्वं चिदघनं तत् सर्वात्मा स्वरूपं यस्य तादृक् तेन न तेन सर्वेण आच्छादितम् इति शुद्धं स्वभित्तौ च अनतिरेकिणो अप्यतिरेकिण इव शिवादेहि। ये स्वभित्तौ अनतिरेकिणो अनतिरेकिणो अपि अतिरेकिण इव तत्र दर्पणे ये हस्ति प्रतिबिंब हस्तिनः प्रतिबिंब इति न्यायेन अनतिरेकिणोऽपि अतिरेकिण इव शिवादेः क्षित्यन्तस्य विश्वोन्मीलकत्वात् ध्रुवं निश्चितं कृत्वा अनाद्यं सर्वादिभूतं कारणं सिद्ध्यति। तदुक्तं प्रत्यभिज्ञायां यदसत् तदसद्युक्ताः नासतः सत्स्वभावतः। ये असत ये गीतायां यत् उक्तं नासतो विद्यते भावो न भावो विद्यते सतः उभयोरन्तर उभयोः किं वर्तते उभयोः तत्त्वदर्शिभिः नासतो विद्यते भावो न भावो विद्यते सतः तत् प्रतिविज्ञा ईश्वर प्रतिविज्ञायां मुक्तं यदसत् तदसद् सद्युक्त्या नासतः सत्स्वभावतः सतोपि न पुनः सत्ता लाभेन अर्थो अथ उच्यते। कार्यकारणतालोके सान्तर विपरिवर्तिनः उभयेन्द्रिय वेद्यत्वं तस्य कस्यापि शक्तितः। यो असत् असदैव असत् सद्भावं न प्राप्नोति सतः अपि सत्तालाभेन सह उभयोः कार्यकारणमपि विश्वकारणत्वाद् एव अप्रमेयम् अतश्च इदमीदृक् इति निर्देष्टुम् अविधातुम् अशक्यम्। एवं च अनौपम्यं न विद्यते उपमान्येन सादृश्यं यस्य तदतिरिक्तस्य अभावात् इत्यर्थः। आभासाद ईषत् प्रकाशात् निष्क्रांतं न संकुचित ईषद न संकुचित ईषद भाति इत्यर्थः। विश्वस्य तत्सामरस्येन स्थितेर्भेदोपशमात् परम शांतं न च सदाशिव ईषदशा वत् अवयवकल्पमपि तत्र विश्वम् अतः सर्वावयववर्जितम् इत्युक्तं व्यापकं सर्वतो भद्रं केन नाम न रूपेण कल्याणकारी व्यापकम्। केन नाम न रूपेण कल्याणकारी व्यापकम् अर्थात व्यापकं सर्वतो भद्रं व्यापकस्य
अत्र ये नैरुक्तिकी व्युत्पत्तिः सर्वतोपतनं परितः यत् सर्वत्र कल्याणकारी भदि कल्याणे इति धातुः भवति केन नामन रूपेण कल्याणकारी व्यापकम् अर्थात् सर्वरूपेण व्यापकं कल्याणकारी भवति एव इति चिदचिद् व्यापकम् इत्यनेन स्फुटीकृतं सर्वज्ञाद् इति सर्वज्ञो नित्यतृप्तश्च इत्यादिना विज्ञानघन इति चिद्घनम् इत्यनेन स्वानन्देति यथा स्वप्रकाशः प्रकाश उच्यते तथा स्वो अनन्यापेक्षः आनन्दश्चमत्कारात्मा विमर्शो यस्य तादृशा आनन्देन नन्दितं समृद्धम्। न तु विषयसुखवद्ग्राहकविमृश्यं निष्क्रान्ता आनन्दा अनवच्छिन्नाश्चमत्कारा यतः विकल्पेभ्यः आचारेभ्यः अक्षरेभ्यः भ्यश्च निष्क्रान्तम् अक्षरं जीवो वाचक मंत्र कलात्मा च कल्पनया हीनमद्वैतं प्रतिपक्षरहितम् अनुत्तमं चिदघनम् अद्वैतम् अतश्च तेषाम् ओम तत्सद्ब्रह्मणे नमः कल्पनया हीनम् अद्वैतं प्रतिपक्षरहितम् अनुत्तमं चिदघनम् अद्वैतम् अतश्च तेषां जीवानां यन्मलं मायाशक्ति उत्थितः रूपगोपात्मना तत्र मलं मायाशक्त्या उत्थितम् आणवं मलम् इति स्वरूपगोपनात्मका संकोचक तत्प्रशमकृत् नित्योदितं सदा स्फुरत् निष्क्रांता विकाराः समग्र जगज्जनम सत्ता विपरिणति आदयो यस्मात् एवं परम विश्वापूरकं नित्यम अकालकलितं निर्मलम अस्पृष्टाणवमलं निरुपप्लवमागन्तुकं मायीय कार्ममलहीनं यथा अद्वितीयत्वादुपमा साम्यं मस्य न केनचित् तथोपमानमपि न किंचिदस्ति सर्वैर्भावैर्बुद्धिधर्मैर्विवर्जितं सर्वेषां पृथिव्यादित्वानां या रूपकलाः कल्यमानानि स्वरूपाणि ता अतिक्रम्य स्थितम् अचलं शाश्वतं प्राग्वत् विभुम् ईश्वरं जडेषु च अजडेषु स्थितं तद्विना तेषां स्थितेरयोगात् एतेन हृदिस्थमित्यादिना व्यक्तीकृतं सर्वभूतानां हृदि ग्राहकपदे अंतर अनुप्राणकत्वेन स्थितं सत् सर्ववस्तुषु प्रेरकं तद् ग्राह्य तत्तद् ग्राह्य कार्यनिष्ठं गृहीतृकर्तृता प्रदम् इत्यर्थः अतश्च तेन रहितं न किंचित् दृश्यते प्रकाशमानस्य तत्प्रकाश्यैक्यात् अत एवं तस्मात् सर्वगतं देवं यत् विश्वं तत् सर्वमेव परमेश्वर एको द्वितीय इत्युक्त्या परमाद्वैत रूपता निर्वाहिता सर्वज्ञ इत्यादि प्रागेव व्याकृतम् एवं ईदृशो नाथस्य इच्छाख्याशक्तिरीदृशी एव कार्यता इति जगदसंसर्गसंहार कार्यादेव वक्तुः चिन्नाथस्य सामर्थ्यात्मा सा अनुमीयते यथोक्तं प्रत्यभिज्ञायाम् फलभेदादारोपित भेदः पदार्थात्मा शक्तिः इति तस्यैव ये फलभेदात् ये यस्याम आरोपित भेदः पदार्थस्य आत्मा शक्तिर्भवति तस्यैव शक्तिमता तत् कार्यं पराद्वितीया शक्तिराभास्यत्वात् आभासनात्म ज्ञानशक्तिमयम् इत्यावत् अतएव सूर्यरश्मादिवत् अभिन्नैव एवं रूपतया तया एव हि स्फुरितासौ सर्वेषामानन्दकरी शिवावेश हेतुः अतश्च भद्रा कल्याणिनी प्रोक्त शिवेच्छानुगतत्वेन वर्तमाना अतश्च तत्स्वभावत्वात् शान्ता निर्विकारा अत एवं रूपत्वादेव नित्यमनुग्राहिका आत्मा अनुग्राहिका सर्वं च क्रियाशक्त्या निर्मितम् एतज्जगत् तस्या एव विश्वाभासात्मनः शक्तिर्विवर्तो विचित्र रूपतया वर्तनम् अतश्च नान्यतो भवेत् तत्शक्तिकृतत्वं विना अन्यस्यैव अभावात् यथोक्तं शिवसूत्रेषु स्वशक्तिप्रत्ययो अस्य विश्वं सर्वमङ्गलायामपि शक्तयोस्य जगत्कृष्णं शक्तिमास्तु महेश्वरः सानन्दातु पराशक्तिर्निरानन्दः परः शिवः सर्वज्ञादिगुणा येष शिवस्य परमात्मनः
शाक्तास्ते नान्यतो दृष्टाः यन्यथा अनुपपत्तितः। ते गुणाः, तत्र गुणा इति मंत्राः इत्यपि अस्य संगतिः शक्यते। सानन्दा तु पराशक्तिर्निरानन्दः परशिवः। अत्र निरानन्दः परशिवः नाम आनन्दस्य अभावः नास्ति, आनन्दोत्तीर्णत्वात्। आनन्दः पराशक्तिः आनन्दात्मिका भवति और परशिवः आनन्देन आनन्देन उल्बणेन हर्षेण वर्तते सानन्दः। उल्बणः आवारकत्वं, बन्धकरत्वं, उल्बणम् उपबृंहतेन आनन्देन वा। आनन्दोल्बणत्वादेव च शक्तिः समुल्लसन्ति सर्वज्ञादिगुणषट्काभास रूपा इत्याह। सर्वज्ञादिगुणा ये च शिवस्य परमात्मनः शाक्तास्ते नान्यतो दृष्टा यन्यथा नुपपत्तितः। ये सर्वज्ञत्व, नित्य तृप्ति और अनादि अनादि बोधः, स्वातंत्र्यम, अपरः किमासीत् नित्यमूलदृक्शक्तिधाम और आनन्त्यम, तत्सर्वं वस्तुतः शाक्ता एव भवन्ति। स्वतः शिवे एतेषां न एतेषां स्थितिर्न भवति। शाक्तास्ते नान्यतो दृष्टा अन्यथा अनुपपत्तितः। अन्यथा शिवे सर्वज्ञत्वादि धर्माणां शिवे उपस्थिति शिवे स्थितिर्न सिद्ध्यति। एकः शिवस्तथैका तु शक्तिरेव हि शाश्वती। यथा शिव एकः तद् अविनाभावभूता शक्तिरपि एका। अभिन्ना द्वैत संस्थाना सैवैका समुदायिनी इच्छारूपा शिवस्येषा अभिन्ना सर्वतोमुखी किंचित उच्छूनतापत्ति सदा सार्वज्ञाति गुणास्ततः। यद समरसीभूताः तदानीं न्यूनातिरेक अविनाभावः। किंचित उच्छूनता यदानीम् आयाति शक्ति तत्वे तदानीं सार्वज्ञत्वादि गुणानां सर्वज्ञत्वादि गुणत्वेन शक्तिः स्थितिर्भवति। तदस्माभिः षट्त्रिंशत् तत्त्वसन्दोह इत्यस्मिन् अधीतम्। ज्ञानरूपा तु सैवेका यदा संबोधयत्यलं बोधो यनादिरत्यन्तः परं ज्ञानं तु सा स्मृता ज्ञानशक्तिरिति ख्याता सर्वज्ञादिगुणास्पदा। सा ज्ञानशक्तिः रूपेण कदानीं तस्य शक्तिः ज्ञानशक्तिरूपेण यदानीम् उच्छूनताम् आपद्यते तदानीं सा ज्ञानशक्तिः तदानीं सर्वज्ञा भवति। यदा स्वातन्त्र्यशक्तिः तदानीं सा अलुप्त दृक्शक्तिधामवती भवति। इदानीं वर्णरूपाष्टभेदेन स्फोटादिध्वनिरूपिणी क्रियाकरणरूपिणी शक्ति वर्णरूपाष्टभेदेन अष्टवर्ण अकजट तप यशादि अष्टभेदेन स्फोटादिध्वनिरूपिणी। अत्र वर्णानाम् अकारादिवर्णानाम् अत्र अभिप्रेतः। सा अकारादिरूपेण अष्टाविधा ध्वनिः अपि यत् प्रोक्तं कस्मिन् प्रोक्तं ये भर्तृहरिणा प्रोक्तं उदाहृतं वा। घोषोरावस्वन शब्दस्फोटाख्यो ध्वनिरेव च झांकारो ध्वंकृतिश्चैव यष्टो शब्दाः प्रकीर्तिताः। अत्र अष्टविधा शब्दाः शब्दानां समन्वयः अकारादि अष्टवर्गेण क्रियते। वर्णरूपाष्टभेदेन स्फोटादिध्वनिरूपिणी मातृका सा विनिर्दिष्टा क्रियाशक्तिर्महेश्वरी। स्पष्टं जातं। ज्ञानशक्तिः किं, सर्वज्ञाते अलुप्त स्वतंत्र शक्तिः किम्, और क्रियाशक्तिः करणरूपिणी क्रियाशक्तिः अष्टवर्गात्मिका अष्टवर्गरूपेण स्फोटादिध्वनिरूपिणी भवति। तदानीं सा मातृका इति नामधेया, सा एव क्रियाशक्तिः। क्रियाख्या परमा सा तु सर्ववाङ्मयरूपिणी। वाङ् अत्र आगमेषु विमर्शप्राधान्यात् वाङ्मयरूपिणी क्रिया वाक् एव क्रियाशक्ति इति मन्यते। अतश्च प्रोक्त सर्वज्ञत्वादिगुणास्पदं स्मृता ज्ञानशक्त्यविनाभावभावित्वात् सर्वज्ञता नित्यतृप्ति अनादिबोध अनन्तशक्त्याख्यानां गुणानां
सैव च पराशक्तिर्गृहीत ज्ञान शक्ति भूमिका यदा विश्वसर्गादौ स्वतंत्रा अतएव सदैव अलुप्त शक्तिर्भवति। विश्वसर्गादौ स्वतंत्रा सा एव नित्यमलुप्त दृक्शक्ति। नित्यमलुप्त दृक्शक्ति नाम न यथा वेदांते वर्तते न दृष्टुर्दृशेर्विपरिलोपो विद्यते अपरिणामित्वात्, सा एव अत्र आगमेषु नित्यमलुप्त दृक्शक्ति इति अलुप्त शक्तिः और क्वचित् आगमान्तरे नित्यमलुप्त दृक्शक्ति इति अपि अस्याः निर्देशः प्राप्यते। तथा सैव करणरूपिणी निर्माणरूपा सती क्रियाशक्ति रुच्यते। कथमक्रमाया अपि ज्ञानशक्ति सक्रम क्रियारूपता। तो सा अष्टवर्गात्मिका, अष्टविध ध्वनियात्मिका और एवं पंच ये षड्गुणोपेता स्वातंत्र सर्वान्ते किं भवति अलुप्त अनंत्य शक्ति। अनंत शक्त्या ये आहत्य अत्र सप्त भवन्ति। पंचशक्तयः सन्ति और षष्ठः अनंत शक्ति। अनंत शक्ति तत्सर्वम् आहत्य स्वतंत्रा अलुप्त शक्तिर्भवति। तदा सैव करणरूपिणी निर्माणरूपा सती क्रियाशक्ति रुच्यते। अक्रमायापि ज्ञानशक्ति सक्रम क्रियारूपता कथम इत्याशंक्याः वर्णरूपा। बोधो हि स्वातंत्र्य सार स्फुरतात्म विमर्श शक्ति परमार्थः। ज्ञानशक्तिः सक्रम क्रियारूपता कथम भवति इति वीप्सायां प्रोक्तं वर्णरूपा। वर्णरूपा कथम बोधो हि स्वातंत्र्य सार स्फुरतात्मा विमर्श शक्ति परमार्थः खलु बोधः। अन्यथा अस्य च मत्कर्तृत्व आत्मबोधकत्व अनुपत्तौ आकारधारित्वमात्रेण जडस्फटिकादितुल्यता एव। यदि स्वातंत्र्य सार स्फुरतात्मक विमर्श शक्ति परमार्थः ज्ञानं न स्यात् तर्हि जडस्फटिकादितुल्यता एव यस्य केवलं यत् आकार एव तावत् भवति तादृशं स्यात्। तादृशी क्रियाशक्ति स्यात् न ज्ञानशक्ति स्यात्। आकारो न मज्जनादेरपि च अनुपपत्तिर्बोध विविक्तस्य तद्हेतोरप्रकाशनेन असिद्धेरिति बोधः इति। तत्र जडस्फटिकादितुल्यता कथं स्यात्। आकार उन्मज्जनादेरपि आकारादीनां आकारादि साकारत्वे सति अपि अनुपपत्तिः बोध विविक्तस्य बोधात् पार्थक्यात् बोधात् पृथग्भूतायाः तद्हेतोः प्रकाशनेन असिद्धेरिति बोधः। तद्हेतोः बोधस्य हेतोः प्रकाशनेन तस्य जडत्वात् तस्य किं विमर्शशक्तिरूपेण तस्य सिद्धिर्न भविष्यति। बोधः स्फुरत्तात्म परवागरूप अहं विमर्शात्मक कर्तृत्व सत्तत्व एव। तर्हि बोधः किं। बोधः स्फुरत्तात्मक परावाग्रूप अहं विमर्शात्मक कर्तृत्व सतत्व एव तावत् बोधः। स्वभावम् अवभासस्य विमर्शं विदुः। यत्किमपि अवभासः भासते तस्य स्वभावः विमर्श इति नामधेयः। चिति प्रत्यवमर्शात्मा परावाक्। वाक्यपदीयेऽपि वाग्रूपता चेदुत्क्रामेद् अवबोधस्य शाश्वती न प्रकाशः प्रकाशेत सा हि प्रत्यवमर्शिनी। यदि अवबोधस्य वाग्रूपता उत्क्रामेत तो प्रकाशः न प्रकाशेत, अतएव विमर्श एव प्रकाश स्वभावः। इत्थं बोध स्वातंत्र्यात्मा परा एव वाक्शक्ति पश्यन्त्यादि पर्यंत स्थूल सूक्ष्म स्थूल शब्दनात्मा ध्वनिरूप। इदानीं घोषो राव स्वर स्वनः शब्द स्फोटाख्यो ध्वनिरेव च झांकारो ध्वंकृतिश्चैव अष्टौ शब्दा प्रकीर्तिता। अष्टवर्गात्मिका तदनन्तरम् अष्टवर्णात्मिका अष्ट ध्वनियात्मिका। शब्दात्मिका तो जाता अष्टवर्गात्मिका और तस्य मातृका वर्णात्मिका। इदानीं ध्वनियात्मिका ध्वनिरूपा घोषो राव स्वनः शब्द इत्यादि रीत्या
अष्टध्वनिरूपा अपि ये भवति वाक्शक्तिः क्रियाशक्तिः। स्वच्छन्दोक्तदृशा दीताज्ञाभः प्रथमभेदितकांस्य प्रभो सवंशनिभः भ्रमरी वै पञ्चमतन्त्री सदृग अखिलतन्त्रीगः घण्टा समोऽम्बुधसदृग् वाताः तन्त्रिका समानश्च श्राव्यो दशधानादः क्रमेण सूक्ष्मतया। स्वच्छन्द ये नादानुसंधानं कुर्वन्ति। भवता नादश्रवणं क्रियते दिवाकर जी? नादश्रवणं किञ्चित् सप्तशती पाठस्य आदौ जी सप्तति पाठः भवति। तस्य सावर्णी सूर्यतनयो यो मनु कथ्यतेष्टमः। सावर्णी इत्यस्य पूर्वं किञ्चित् ओङ्कारस्य नादस्य चिन्तनं करणीयम्। जी जी सर्वान्ते यद् भवति सावर्णिर्भवता मनुः, तदनन्तरं पुनः नादश्रवणं क्रियते। जी जी यतोहि यत् सर्वसत्य अस्य प्रतिपाद्या भगवती अपि वागात्मिका एव। जी दुर्गा सप्तशत्याः तो स्वच्छंद तंत्रे दीप्ताग्न्याभा प्रथम विस्फुल्लिंगा अग्निसदृशः भुगभुगायते अग्निर्भुगभुगाविते भेदित कांस्य प्रभवंस वंशनिव। द्वितीयः कांस्य ध्वनि भवति, तदनन्तरं वंशी रवः भवति, तदनं भ्रमरीवत् चिञ्चिणी इति भवति तंत्री सदृशं। पश्चात् घण्टानादः भवति। नादश्रवणेन कर्णयोः कर्णपुटयोः अङ्गुली दत्वा ये नादानुसन्धानं कुर्वन्ति। तदनन्तरं भवति घण्टानादः, तदनन्तरं मेघगर्जनं भवति। अम्बुदसदृश दृग्वाताः तन्त्रिका समानश्च। तदनन्तरं तन्त्रीरवः वीणानादः भवति दशमः नादः। तत्र दीप्ताग्निम् आरभ्य तंत्रिका सदृशं यद् नादः भवति तत् सूक्ष्मत्वतारतम्येन भवति इति अस्मद्गुरुनिरुक्तनीत्या। अस्मद्गुरुः नाम स्वच्छन्दतन्त्रे अस्य ये कः वर्तते क्षेमराजः। स्वच्छन्दतन्त्रस्य व्याख्या वर्तते अस्य स्वच्छन्दतन्त्रस्य व्याख्या क्षेमेन्द्रेण स्वच्छन्दतन्त्रस्य व्याख्या अध्ययने कृता। क्षेमराजेन उद्योतकारः अभिक्षेमराजः। तो ये अस्मद्गुरोः इति कथं लिखति? उद्योतकारः अभिक्षेमराजः, स्वच्छन्दतन्त्रस्य व्याख्याकारः अभिक्षेमराजः। एतत् कथम्? ये कः भवतां पुरतः ग्रन्थः वर्तते? वर्तते स्वामीजी। पठ्यताम्, अस्य उद्योतं पठ्यताम्। इत्यस्मद्गुरु निरुक्तनीत्या अष्टविध शब्द व्याप्तिरादिक्षान्त पंचाशद वर्ण भट्टारक रूपतया समस्त मंत्रादिमय शुद्ध जगत जननी अज्ञाता माता मातृका परमेश्वरी क्रियाशक्ति एषैव चाक्रमापि समस्त वाच्यवाचकात्म वाङ्मयाभासरूपतया सक्रमा क्रिया उच्यते। तदुक्तं प्रत्यभिज्ञायाम्।
सक्रमत्वं च लौकिक्यः क्रियायाः कालशक्तितः घटते नैव शाश्वतया प्राभव्यः स्यात् प्रभोरिव इति तथित्थं स्वस्वातन्त्र्याभासितक्रमात्मा एवं क्रियेति सा प्रोक्ता एकानन्यस्वभावजः स्वभावोत्था स्वभावार्था स्वस्वतः सोदिता शिवः एका अद्वयात्मापि एवं इत्युक्तदृशः क्रमारूषिता सती पारमेश्वरी शक्तिः क्रिया इत्युक्ता सा च न केवलं नान्यस्मात् स्वभावात् जायतः इति अनन्यस्वभावजा अपि तु स्वभावादेव उत्थानं विश्वरूपोच्छलता यस्यास्तादृशीति व्यतिरेकेण अन्वयेन च स्वातन्त्र्यम् अस्या दर्शितम् स्वयं विश्वात्मतयोच्छलितापि स्वत इति स्वत्र रूपे स्थिता न च विश्वेन आच्छादिता अपि तु सोदिता स्वप्रकाशा अतएव स्वे स्वानतिरिक्ता भावा भवन्तो अर्था विश्वे पदार्था यस्याः सा तथा अतश्च स्वा आत्मभूता विशेषा भासनाद् विश्वस्य ततश्च शिवा स्वच्छ स्वच्छंद प्रकाशात्मरू शिवरूपा तदुक्तं प्रत्यभिज्ञायाम् या चैषा प्रतिभा तत्तत् पदार्थक्रमरूचिता अप्रमानन्तचिद्रूपः प्रमाता सा महेश्वरः इति एतत् स्फुटयति व्यतिरिक्ता न चैवैषा कर्तृत्वं शक्तिरुच्यते जो ह्यर्थे भिन्नक्रमः यतः व्यतिरिक्ता न चैवेषा कर्तृत्वं शक्तिरुच्यते अस्मिन् चकारः अर्थे भिन्नक्रमः कथं यतः कर्तु स्वतन्त्रस्य भावः स्वरूपमेव धर्मान्तर प्रतिक्षेपेण कर्तृत्वं स्वतन्त्रः कर्ता इति व्याकरणे प्रसिद्धं स्वतन्त्रस्य कर्तुः भावः स्वरूपमेव धर्मान्तर प्रतिक्षेपेण कर्तृत्वं स्वतन्त्रः कर्ता कर्तुरीप्सिततमं कर्म ईप्सिततमं भावे स्वातन्त्र्यं तदेव च शक्तिः अग्रे पठ्यताम् तदेव च शक्तिः शकनं सामर्थ्यं समर्थादन अनतिरिक्तम् उच्यते अतो व्यतिरिक्ता एषा न भवति तदुक्तं श्री विज्ञान भैरवे शक्तिमतोर्यस्माद् अभेदः संव्यवस्थितः अतस्तद्धर्मधर्मित्वात् पराशक्तिः परात्मनः परमात्मनः या पराशक्ति परात्मनः या पराशक्तिर्भवति सा तयोः धर्मधर्मित्व संबन्धः धर्मी परात्मा धर्म धर्मित्वम् अधर्म पराशक्ति कथम एतत् यतो हि शक्तिमतोः अभेदः भवति अग्रे पठ्यति ननु यदि शिवः शक्तिमान् जगद्रूपतया स्फुरति तदयं विकारित्वात् माया तत्त्ववद् उपादानं जातः इति तदधिष्ठात्र तन्निमित्तकारणरूपेण कर्तृत्वरेण भवितव्यम् यदि शिवः शक्तिमान् शिवः जगद्रूपतया स्फुरति तदयं विकारित्वात् माया तत्त्ववद् उपादानं जातः मायायाः उपादानं भवति मायामारभ्य पृथिव्यन्तं तत् उपादानत्वं भवति तद्वत् शिवस्यापि उपादानत्वे सति विकारित्वं भविष्यति तदधिष्ठात्र निमित्तकारणरूपेण कर्तृ अंतरेण भवितव्यम् तथा भोगसाधनसंसिद्धे भुग्गेच्छोरस्य मंत्रराट्
जगद उत्पादयामास मायां विक्षोभ्य शक्तिभिः। ये श्री पूर्व शास्त्रे एवं निगत वैष्णवेषु अपि एवम् एव मन्यते। वैष्णव शास्त्रेषु अपि स्वशक्त्या त्रिगुणात्मिकायां प्रकृत्यां क्षोभम् उत्पाद्य स भोगेच्छुः मंत्रराट अर्थात ईश्वरः जगतीम् उत्पादयति। अग्रे पठ्यताम्। इति श्री पूर्व निरूपित नीत्या इति श्रीपूर्व निरूपित नीत्या तत्क्षोभकेन केनचिद् अनंत भट्टारक कल्पनेनापि भाव्यं याशंक्याः शिवस्य परिपूर्णस्य स्वतन्त्रस्य विभोर्यतः कः कर्ता क्षोभकः को वा तस्मात् अद्वैतता अद्वैतता शिवे शक्त्यो अस्य जगत्कृष्णं शक्तिमानस्तु महेश्वरः इति स्थित्वा विश्वात्मत्वात् परिपूर्णस्य शिवस्य चिदानन्दघनस्य भगवतो मृत्युजितः पारिपूर्ण्येन अन्यान् अनपेक्षत्वात् स्वतन्त्रस्य विभोर्व्यापकस्य क कर्ता कश्च क्षोभकः न कश्चित् स्वतन्त्र चिद रिक्तस्यान्यस्याभावात् यत एवं तस्मात् शिवे शिवभट्टारके अद्वैतता परमाद्वयरूपतत्त्वं न तु द्वैतस्य नामास्ति तदुक्तं श्री भगवता कात्येन पूर्ववार्तिके सिद्धे अभिनव गुप्ता पुरापि यद् अस्मद्गुरुणा यद् लिखितम् अनेन जी अस्मद्गुरुणा यद् पुरा एकवारम् आगतं तत्रापि अभिनवगुप्ताचार्य एव अभिप्रेतम् अस्ति। जी जी सिद्धे व्याप्तृत्वे भेदविरोधात् तद्भेदो विश्वस्य अभेदः कथं व्याप्तृत्वे सिद्धे व्यापकत्वे और भेदस्य विरोधात् भेदाभावात् प्रतियोगित्वात् विश्वस्य अभेदः शिवः विश्वे अभेदात्मना शिवः स्थितः इति एतावता प्रतिपादितम्। व्यापिना विश्वस्य चेतना चेतनस्य भेदः तदित्थं विश्वात्मत्वेन यत्तस्य सर्वशक्तित्वं सा शक्तिरुपचर्यते तया तु कुरुते सृष्टिं स्थितिं संहृतिमेव च करोति भगवान् सर्वं सर्वातिरोभावम् अनुग्रहम्। यतो हि भगवान् सर्वशक्तिमान सृष्टि संहारं करोति और तिरोभावम् अपि करोति। तिरोभावम् और अनुग्रहं करोति पंचकृत्यः परमेश्वरः। यतो हि यत्तस्य सर्वशक्तित्वं इत्यादि सर्वशक्तित्वादि यतो हि भगवान् वर्तते सर्वशक्तिमान सा शक्तिरुपचर्यते तया शक्त्या भगवान् सृष्टि से संहार और तिरोधान और अनुग्रह इति पंचकृत्येषु प्रवर्तते। यत् सर्वशक्तित्वं भगवतः सैवास्य शक्तिः स्वातन्त्र्यादेव विश्वशक्तिर्भगवान् स्वशक्ति प्रचयो अस्य विश्वम्। अग्रे उपचर्यत इति भेदेन उपचर्यत इति भेदेन शिवात् परं व्यवह्रियते न तु तात्विको जगतः शिवशक्तेरपि शिवात् कश्चित् भेदो घटते तदुक्तं प्रत्यभिज्ञायां फलभेदादारोपित भेदः पदार्थात्मा शक्तिः। अत्र यत् अद्वैतं यत् प्रोक्तं तदद्वैतम् अत्र आगमेषु किञ्चित् विशिष्टं भवति। उपचर्यति भेदेन शिवात् परं व्यवह्रियते न तु तात्विको जगत शक्ति शिवशक्तेरपि शिवात् कश्चित् भेदः घटते। तत्ततः शिवशक्तेः अपि शिवात् और जगतः भेदः न सिद्ध्यति। फलभेदाद् आरोपित भेदः पदार्थात्मा शक्तिः इति तया च स्वव्यतिरिक्तया शक्त्या
भगवान् सर्वं करोति। स्व अव्यतिरिक्तया अर्थात स्वस्मिन् अविनाभावभूता स्वस्मात् यस्याः व्यतिरेकः नास्ति तादृश्या शक्त्या भगवान् सर्वं करोति, अर्थात भगवतः सर्वकर्तृत्वं भवति। एतदेव सृष्ट्या इति विशेषोक्त्या स्फुटीकृतम्। एतदेव भागेन दर्शयति। क्रियाशक्त्या तु क्रियाशक्त्या तु सृजति ज्ञानशक्त्या जगत्स्थितिं संहारं रुद्रशक्त्या तु तिरोभावं तु वामया अनुग्रहं ज्येष्ठा तु कुरुते नात्र संशयः। एकैव शक्तिपतः शक्तिः नित्यभेदात् ज्येष्ठादिरूपतया ज्येष्ठादिरूपतया उच्यते। उच्यते इत्याह। ये वामा, ज्येष्ठा, रौद्री, अंबिका इत्यादि एकैव शक्तिमतः शक्तिः कृत्यभेदात् ज्येष्ठादिरूपतया उच्यते। क्रियाशक्त्याः सृष्टिः, ज्ञानशक्त्या स्थितिः, संहारः रुद्रशक्त्या संहारः, वामया अनुग्रहम् और न तिरोभाव वामया अनुग्रह और वामया तिरोधानम और ज्येष्ठया अनुग्रहं करोति। एकैव शक्तिमतः शक्ति कृत्यभेदात् ज्येष्ठादिरूपतया उच्यते इत्याह। कृत्यं पंचविधं शम्भोर्जगतो दृश्यते यतः क्रियमाणं विकल्प्यं तत् सर्वज्ञस्य विचेष्टितम्। तो पंचविधम यद परमेश्वरे शंभोः पंचविधम कृत्यम यद दृश्यते जी, तो तत् किं भवति? सर्वज्ञस्य विचेष्टितम्, सर्वज्ञेन हेलया यस्य इति वा यस्य संवित्तिः क्रीडत्वेन अखिलं जगत् तत् सर्वं पंचविध कृत्यं भगवतः विचेष्टितं भवति क्रीडया एव, तत्र लीलया वर्तमानः। तदित्थं यतस्ततः शक्तिरेषा शिवस्यैव अनुमीयते। सर्वस्माद् आभासमानाद् आभासनरूपा शक्तिराभासकस्य शिवनाथस्य चिदात्मनः न तु अन्यस्य कस्यचित् अनुमीयते निश्चीयते। अर्थात शिवाविनाभाव शक्तिरेव अत्र पंचकृत्य विधात्री वामा, ज्येष्ठा, रौद्रा, अंबिका इति रूपेण व्यवह्रियते। आत्मानवो ह्यनन्ताश्च मलेनैव निरोधिताः तेनुगृहीता परया परमेशया स्वेच्छ इच्छया। पूर्वनिर्णीत माया शक्ति संकोचात्मना मलेन आणवेन निरोधिता ग्राहिता पूर्णम् अन्यताभिमानः अत एव अनंता आत्मानवः ते च परया परमेशेच्छया अनुगृहीता प्रापित परमेश्वराभेदः तदित्थं शिवः शक्तिदशात्मा च त्रितत्त्वं चेत्यनुत्तमम्। शिवशक्त्योस्तावत् उक्तदृशा परमोत्कृष्टत्वम् आत्मनस्तु संकोचाभासवतोऽपि चित्प्रकाशात्मतैव ग्राहकत्वात् उत्तमत्वम् मत्वम्। तदेवं परमशिवभट्टारकः शिवशक्त्यात्माख्य तत्त्वत्रयात्मना स्फुरित्वा पुनरपि स्वातन्त्र्यात् एवं परमशिवभट्टारकः विगत श्लोके प्रोक्तं शिवयोः एव उक्तदृशा उक्तन्यायेन आत्मानवो अनन्ताश्च मलैनेव निरोधिता तेन गृहीता परया परमेशस्य च इच्छया इति अनया रीत्या ये शिवयोः परमोत्कृष्टत्वं ये अनुग्राह्या सन्ति आणवाः ते संकोचावभासतोपि प्रकाशात्मतया एव तेषां ग्राहकत्वं भवति, स्वातन्त्र्येण न। तो उत्कृष्टत्वं
त्रिसॄणाम् उत्कृष्टत्वम् अणूनाम् अर्थात् शिवस्य शक्तेः नरस्य च किन्तु उत्तमत्वं चित्प्रकाशात्मतया एव येषाम् अणूनाम् उत्तमत्वं भवति उत्कृष्टत्वं परमोत्कृष्टत्वं भवति शिवयोरेव तदेवं परमशिवभट्टारकः शिवशक्त्यात्माख्यतत्त्वत्रयात्मना अत्र शिवशक्ति आत्मा इति तत्त्वत्रय इत्यत्र नर इति स्थाने आत्मा लिखितं स्वच्छन्द अस्मिन् नेत्रतन्त्रे तद्मनसि स्थापनीयं स्मर्तव्यं शिवशक्त्यात्माख्य तत्त्वत्रयात्मना स्फुरित्वा पुनरपि स्वातन्त्र्यात् त्रिरूपस्तथा देवो पठ्यताम् त्रिस्वरूपस्तथा देवो रुद्रो विष्णुः पितामहः करोति षड्विधां सृष्टिं चतुर्भेदविभेदिताम् त्रिस्वरूप इत्येक एव त्रिमूर्तिः सृष्टिमिति स्थिति संहृति उपलक्षणपरम् षड्विधत्वं चतुर्वेदत्वं च दर्शयति प्रेतनारकतिर्यञ्च सदेव मुनिमानुषं जरायुजाण्डजं देवी तथा संस्वेदजोद्भिदं द्विजं शक्त्या तु भगवान् सर्वं करोति हि विभुत्वतः चतुर्भेदं जरायुजम् अंडजं स्वेदजम् उद्भिजं चतुर्विधभेदं चतुर्षु भेदेषु प्रेत नारक तिर्यक इत्यादीनां सर्वेषाम् अंतर्भावः भवति शक्त्या तु भगवान् सर्वं करोति हि विभुत्वतः यतो हि विभुः अतः शक्त्या भगवान् सर्वं करोति सर्वं पंचविधं कृत्यं सम्पादयति प्रेतनारक सृष्टिः तामसी किंचित् अपचित् तमस्का तु पशुपक्षी सरीसृपात्मत्रियक सृष्टि दैवी सृष्टि सात्विकी मौनी रजः सत्वमयी मानुषी रजस्तमोमयी तदुक्तं श्री स्वच्छन्दे प्रथमं तामसीं सृष्टिं करोति तमसोत्कटां नरकान् विविधाकारान् पशून् वै स्थावरान्तकान् तमो रजः समावेशान् मानवान् संसृजेत् पुनः रजः सत्त्वसमाविष्टः सृजेन मुनिवरेश्वरान् गतनिद्रः प्रबुद्धस्तु सत्त्वाविष्टो जगत्पतिः सृजेद्देवान् स लोकेशान् पूर्वैव व्यवस्थया इति जरायुजा यथा पूर्वम् अकल्पयत् तो जरायुजा तेषां ये स्पष्टाः सन्ति एतदेव उपपादयति निमित्तकारणं देवो यथा सूर्यो मणिः क्रिया उपादानं तु सा शक्ति संक्षुब्धा समवायतः निमित्तं सन्निधिमात्रेण उपकारी न तो व्यापारावेशेन निमित्तं ये दंड चक्र इत्यादीनां निमित्त कारणम् और उपादान कारणं मृत्तिका इत्यादीनाम् उपादानत्वं कार्यते स्वशक्त्या आभास्यते अनेन विश्वमिति कारणं कर्ता देवो द्योतनादिति सतत्वः परमेश्वरः तस्य च संबंधिनी सैव पराशक्तिरुपादानं सा च समवायतः शिवसामरस्यावस्थितेः संक्षुब्धा विश्वजगज्जननानुगुणा किंचित उच्छूनता कल्पा समाना भूमिम् आश्रितवती तो एतावता यद्भवति तत् शिवसामरस्यावस्थायां भवति उन्मना भूमिः किंचित यदानीं सा एव शक्तिः किंचित उच्छूनताम् आपन्ना भवति तदानीं समना भूमिम् आश्रयति यथा सूर्यो निमित्तकारणं यथा मणेः क्रिया वह्निजनने इति दृष्टान्तः शिवशक्तिसामरस्यमेव स्व अनतिरिक्तम् अपि अतिरिक्तम् एव इदं स्वशक्तिप्रचयोस्य विश्वम् इति असकृत् उल्लिखितम् इति शिवसूत्रादि इष्टनीत्या जगदुन्मीलयति न तु व्यतिरिक्तं किमप्यपेक्षते प्रयोजनाभिलापेन वा केनचित् प्रवर्तते एतावतेव च सूर्यकान्तादिना सह दृष्टान्त दार्ष्टान्तादिक अभावः
यदा सूर्यकान्तमणिः सूर्यस्य प्रकाशम् एकस्मिन्नेव स्थाने तत् संयोज्य सान्द्रीकृत्वा वह्निम् उत्पादयति। वह्नि इत्यादीनाम् उत्पादने सूर्यस्य रश्मिभिरेव तावत् वह्निः दृष्टान्ते दाष्टान्ते सूर्यकान्तमणिः सूर्यस्य एव तस्य वह्नेः उपादानत्वम् और सूर्यकान्तमणेरेव तावत् किं भवति निमित्तं तदैव स्फुटयति यथार्घरश्मिसंयोगात् सूर्यकान्तो मणिर्वहान् तेजः प्रविकरते अत्यर्थम् उभयोर्नैव कामिता। तो सूर्यकान्तमणिः तदनन्तरम् अयस्कान्तमणिः इत्यनेन विश्वम् उन्मीलयति इत्यस्य दृष्टान्त दाष्टान्तिके श्वः विचारयिष्यामः। ओम स्फटिकरजतवर्णं मौक्तिकीम् अक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विदितविविधभूषं दक्षिणामूर्तिमीडे। नारायण। प्रणम्यन्ते स्वामी। ओम।